नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च शरथाय च नमः सूराय च वभिन्दते च नमः वर्मिणे च वरोधिने च नमः च कवचिने च नमः श्रुताय च श्रुतसेनाय च अनन्याय च नमः धष्णवे च प्रमर्शाय च नमो दोताय च प्रहिताय च नमो निषङ्गिने च शुद्धिमते च तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वैश्याय च नमो मेघ्याय च विद्युत्याय च नमः